संस्कृत व्लॉग। ओम नमस्ते, मम नाम पारसः, मम चलचित्र भवतः स्वागतम अस्ति। यथा भवन्तः जानन्ति, अद्य अस्ति होलिका दहन, तथा च कल्ले अस्ति होलिका। अद्य अहं भवन्तं दर्शयामि यत् होलिकायाः विपणि कथं सज्जितो अस्ति। भवान् द्रष्टुं शक्यते, एतदस्ति आपणः, एषः अस्ति आपणः। होलिकायाः कृते पिचकारी अत्र रंगाणि सन्ति, एतद् पिचकारी अस्ति, वायुविस्फोटकम् अस्ति, एतद् अस्मिन् जलं पूरयित्वा बालकाः क्रीडिष्यन्ति। एतदस्ति कालीमन्दिरम्, अत्रैव विपाणि सज्जितो अस्ति, तत्रापि आपणः अस्ति, तत्रापि आपणः अस्ति, तथा च अत्र अस्ति, भवान् द्रष्टुं शक्यते, एतद् अस्ति नङ्गाडा वाद्ययन्त्रमस्ति। शतं रूप्यकाणि दत्त्वा एकं द्वे मिलिष्यन्ति। चलतु अग्रे दर्शयामि, अत्र आपणः अस्ति, तथा च अत्रापि अस्ति। जनाः स्वगृहे कृते स्वबालकाय सामग्रीं क्रेष्यन्ति। अत्र फलं मिलति, द्राक्षफलं। चलतु अग्रे गमनीयम्। मार्गे बहु जनसम्मर्दो अस्ति। अहम् अग्रे आगतवान्, अत्रापि आपणः अस्ति, चलतु भवन्तं दर्शयामि। बहुदिनानि पश्चात् अहं संस्कृत व्लॉग चलचित्रनिर्माणं करोमि, एतस्मात् पश्चात् एवमेव भवति। पश्यतु रङ्गमस्ति, एतदुच्यते गुलाल छत्तीसगढ़ी भाषायां। कर्णकुण्डलः अस्ति, एतदपि कर्णकुण्डलः अस्ति। पिचकारी अस्ति, एतत् रङ्गमस्ति। पश्यतु अहम् अग्रे इतोपि अग्रे आगतवान्, अत्रापि रङ्गं मिलति, अत्र एकः विशेष रङ्गं मिलति, हर्बल् गुलाल, अर्थात् प्राकृतिक गुलाल अस्ति एतत्। एतत् बहु समीचीनं भवति, भवान् अस्यैव प्रयोगं कुर्वन्तु। यदि भवते मम चलचित्रं रोचते तर्हि अनुवचन्तु संस्कृत ब्लॉग। अद्य कृते एतदेव, द्रष्टुं धन्यवादः।